चैवेष्टवियोजनं शत्रुतो न भयं तस्य दर्शितो वानराजतः न शस्त्रान्नतयोघात् कदाचित् सम्भविष्यति तस्मात् ममेतत् माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं षष्ट्ययनं हि तत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधम् उत्पातं माहात्म्यं समयेन मम यत्रैतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममेतच्चरितम् उचार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृतां प्रतिशिष्याम्यहं प्रीत्या बह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्याङ्गमेतत् माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा मैतत् माहात्म्यं तथा चोत्पतयः स्वाहा पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवसंख्यं जानति कल्याणं चोपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चुग्रासु माहात्म्यं शृणुयान् मम उपसर्गाः समं जानति ग्रहपीडासु दारुणाः दुःस्वप्नं जन्मे दृष्टं सुस्वप्नमुपजायते बालग्रहाविभूतानां बालानां शान्तिकारकं सङ्घातभेदचन्नूनां मैत्रीकरणमुत्तमं दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षभूतपिशाचानां पठनादेव नाशनं सर्वमेतत् माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैर्प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण जा प्रीतिर्मे क्रियते सास्मिन् सकृत्सुचरिते श्रुते श्रुतं हरति पापानि तथा रोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं जन्मे दुष्टदैत्यनिवर्हणं तस्मिन् श्रुते वैरीकृतं भयं पुंसां न जायते युष्माभिः